भगवान की जय। ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य। श्री वीतरागाय नमः। ओम नमो भगवते श्रीमते पार्थिवंकराय द्वादश परिवेष्टाय सुख ध्यानाय पवित्राय सर्वगाय स्वयं भुवे सिद्धाय बुधाय परमात्रे परम सुखाय त्रिलोक्य मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोक्य वशंकराय सत्य ज्ञानाय सत्य ब्राह्मणे धने मंडल मंडल मंडिताय ऋषियारिका श्रावक श्राविका प्रमुख चतुर्संगोपसर्ग विनाशनाय घाती कर्म विनाशनाय घाती कर्म विनाशनाय अपूर्वायाम छिन्न विन्दे मृत्युम अतिकामं रतिकामं क्रोधं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वाग्निभयं सर्वशत्रुभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वमच्चक्रं भयं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारीं सर्वगजमारीं सर्ववासमारीं सर्वगोमारीं सर्वमहेशमारीं सर्वधन्यमारीं सर्ववृक्षमारीं सर्वगुलमारीं सर्वपत्रमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविश्वमारीं सर्वेतरसाग्निभयं सर्ववेदनीयं सर्वमोहनीयं सर्वकर्माष्टकं। ओम सुदर्शन महाराज मम चक्रम विक्रम तेजो बल शौर्य वीर्य शांति कुरु कुरु सर्वजनानंदनम सर्वभव्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेत कर मटन पतन द्रोणा मुख संभानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजानंदनम सर्वदुःख हन हन दय दय पच पच कुट कुट शीघ्रम शीघ्रम यत् सुखं त्रिलोकेषु व्याधि वर्षन् वर्जितम् अभ्यं क्षेमारोग्यं स्वस्तिरस्तु विधीयते। शिवमस्तु गोधन धान्य सदास्तु। चंद प्रभु वासु पूजे मल्ली बलवान पुष्पदन शीतलनाथ मुनि सुरत नैमीनाथ पार्श्वनाथ इत्यभ्यो नमः। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुलगोधन धान्य सदास्तु। श्री श्रद्धं बलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं हरं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पर्यास्त भवतु। ओम नमो हते भगवते श्रीमते प्रक्षिणाशेष दोष कलंसाय दिव्य तेज मूर्ते नमः। श्री शांतिनाथाय शांति कराय सर्व पाप विनाशनाय सर्व विघ्न विनाशनाय सर्व रोगोपशम मृत्यु विनाशनाय।